हरि ओम सुप्रभातम। अद्यतन संस्कृत पाठम आरंभ कुर्मः वा। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। इदानीं अद्यतन पाठः अस्ति विशेष क्रियापदानि एकवचनं बहुवचनम्। अहम् एकवचनं वदामि, भवन्तः बहुवचने परिवर्तनं कुर्वन्तु। अद्य किं कुर्मः, गणद्वयं कुर्मः छात्रान्। एकः हाँ अत्र अस्ति रामगणः, रामगणे अस्ति सिद्धू महोदय, सिद्धू बागेनवर महोदय, अनन्तर गिरीश, भवतः उपनाम किं, गिरीश, अनन्तर लक्ष्मण, लक्ष्मणगणे त्रयः सन्ति, एकः रायप्प जगनूर् महोदय, अन्य भागं गृहीतवान् श्रेयसः सार्वाडः, अनन्तर सम्पत्तः जम्कण्डी। जयः के प्राप्नुवन्ति अनन्तर पश्यामः। बसवराज देवनायक महोदय निर्णायक अस्ति, सः इदानीं रामगणः लक्ष्मणगणकः दर्शयति अपि। प्रथमप्रश्नमस्ति अस्माकं रामगणस्य कृते, सः अस्तु। इदानीं लक्ष्मणगणः एषः, बहु शीघ्रं बहु उत्तमं। रामगणः कः, लक्ष्मणगणः सा केवल दशसेकेण्ड्, हाँ बहु उत्तमम्। इदानीं रामगणः एषा, शीघ्रं शीघ्रं एषा, हाँ बहु उत्तमं। लक्ष्मणगणः का, केवल अवकाश दश सेकेण्ड्, तावदेव अधिकं नास्ति, शीघ्रं। शीघ्रं न वदति वा, का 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 स्त्रीलिङ्गशब्द, का शब्दस्य बहुवचन, भवताम् अवकाशं गतम्। इदानीं रामगणः वक्तुं शक्नोति वा, काः।